शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विरदवक्त्राद्याः पारिषद्याः परः शतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते। नमस्तस्यै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवः शुभं। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। श्रीभीष्म उवाच जगत्प्रभुं देवदेव मनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम्। ध्यायन् स्तुवन् नमस्यंश्च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। येष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं यः परायणं। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्ययः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्टुप् तथा देवो
भगवान् देवकी सुतः अमृतांशोद्भवो बीजं शक्तिर्देवकी नन्दनः त्रिसामा हृदयं तस्य शान्त्यर्थे विनियुज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णुर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशोद्भवो भानुरिति बीजम् देवकी नन्दनः सृष्टेति शक्तिः उद्भवक्षोभणो देव इति परमो मन्त्रः शङ्खभृन्नन्दकी चक्रीति कीलकम् शार्ङ्गधन्वा गदाधर इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामा सामगः सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुसुदर्शनः काल इति दिग्बन्धनः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णुप्रीत्यर्थे सहस्रनाम जपे पारायणे विनियोगः ध्यानम् क्षीरोधन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानां माला क्लुप्तासनस्थः स्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादरिनलिनगदाशङ्कपाणिर्मुकुन्दः भूः पादौ यस्य नाभिर्वियदसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावाशा शिरोद्वौर्मुखमपि दहनो यस्य वास्तेयमप्तिः अन्तःस्थं यस्य विश्वं सुरनरखगोभोगिगन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् मेघश्यामं पीतकौसेयवासं श्रीवत्साकं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथम् नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षः स्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदस्याम मायताक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। विश्वं विष्णुर्वषट्कारो भूतभव्य भवत्प्रभुः
भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधान पुरुषेश्वरः नारसिंह वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवस्तानुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो दाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्टः स्थविरो ध्रुवः अग्राह्यः शाश्वतो कृष्णो लोहिताक्षः प्रतर्धनः प्रभूतस्त्रीककुब्धामा पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुरादर्शः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्मा विश्वरेताः प्रजाभवः अह संवत्सरो व्याळः प्रत्यह सर्वदर्शनः अज सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषा कपिरमेयात्मा सर्वयोग विनिष्कृतः वसुर्वसुमनः सत्यः समात्मा समितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा भभ्रू विश्वयोनिः शुचिस्रवाः अमृतः शाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यग्नो वेदाग्नो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूह चतुर्दंष्ट्रश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्ज गदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः शुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् न मेयात्मा महादृधृक् महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंह सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विस्तृतात्मा सुरारिः गुरुर्गुरुर्तमो धामा सत्य
अमात्यः सत्यपराक्रमः निमिषो निमिषः स्रग्वी वाचस्पतिरुदारधीः अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अहः संवर्तको वह्निरनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृग्विश्वभुक् विभुः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः सिपिविष्टः प्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः रुद्धः स्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशोद्भवो भानुः ससबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मः पराक्रमः भूतभव्य भवन्नादः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृद्युगावर्तो नैकमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपानिधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुर् आदिदेवः पुरन्दरः अशोकस्तारणस्तारः सूरः सौरिर्जनेश्वरः अनुकूलः सतावर्तः पद्मे पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्धिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः सरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवान् मितासनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः परर्दिः परमस्पष्टः तुष्टः पुष्टः सुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः
ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्धोऽनर्धो महाकोशो महाभोगो महाधनः अनिर्विणः स्तविष्टो भूधर्मयूपो महामकः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः यज्ञयुज्यो महेज्यश्च क्रतुः सत्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववसो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप्धर्मकृद्धर्मी सदसक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमिः सत्त्वस्तः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो मृत्तपः सोमः पुरजित् पुरसत्तमः विनयो जयः सत्यसन्धो दासार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिरनन्तात्मा महोदधि सयोऽन्तकः अजो महार्हः स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदिस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वा खण्डपरशुर्दारुणो द्रविणप्रदः दिवः स्पृक् सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिसामासामगः साम निर्वाणं भेषजं भिषक् संन्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणम् शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीदः श्रीसः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमालोकत्रयाश्रयः स्वक्षः स्वङ्गः सतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा
सत्कीर्तिच्छिन्न संशयः उदीर्णः सर्वतश्चक्षुर नीसः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नोमितविक्रमः कालनेमिनिः वीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियः स्तोत्रं स्तुतिः स्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः सूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोधा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः एकोनैकस्तवः कः किं यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाज्ञो वराङ्गश्चन्दनाङ्गदी वीरः विषमः शून्यो घृतासीरचलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृत् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषो द्युतिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो नीलः अमृतासोऽमृतवपुः
सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोधोदम्बरो स्वत्था चानुरान्ध्रनिषूदनः सहस्रार्चिः सप्तजिह्वाः सप्तेदाः सप्तवाहनः अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः अनुर्बृहत्कृशः स्थूलो गुणभृन्निर्गुणो महान् अधृतस्वधृतः स्वास्यः प्राग्वंसो वंशवर्धनः भारभृत्कथितो योगी योगी सः सर्वकामदः आश्रमः श्रवणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मः परायणः अभिप्रायः प्रियार्होरः प्रियकृत् प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिर्हुतभुग्विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विणः सदामर्षि लोकधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्तिः स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्री विक्रम्योर्जितशासनः शब्दातिगः शब्दसहः शिशिरः सर्वरीकरः अक्रूरः पेसलो दक्षो दक्षिणः क्षमिणाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मीः सुविरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सप्तधाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरादिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्य मन्नमन्नादयेव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकीनन्दनः स्रष्टा क्षितीशः पापनाशनः शङ्खबृन्नन्दकी चक्री सार्ज्ञधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः श्री सर्वप्रहरणायुध ॐ नमः इति वनमाली गदी सार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु
वनमाली गदी सार्ङ्गी शङ्खे चक्रे च नन्दके श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गदी सार्ङ्गी शङ्खे चक्रे च नन्दके श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षतो नम इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितं य इदं शृणुयात् नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनः समुद्रः स्यात् शूद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्धमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजां भक्तिमान् यः सधोत्ताय शुचिस्तद्गतिमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं याति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो द्युतिमान् बलरूप गुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गाण्यतिथिरत्यासु पुरुषः पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवः परायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनं न वासुदेव भक्तानामशुभं विद्यते क्वचित् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते इमं स्तवमधीयानः श्रद्धा भक्तिसमन्वितः युज्येतात्मसुखक्षान्ति श्रीधृति स्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो नाशुभा मतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्वौश्च चन्द्रार्कनक्षत्रा खं दिशो भूर्महोदधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वं सयक्षोरगराक्षसं जगद्वसे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचारः प्रथमं परिकल्पते आचार प्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा साङ्ख्यं विद्या शिल्पादिकर्म च वेदाः शास्त्राणि विज्ञान
तत्सर्वमेतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रीं लोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं पठेद्य इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभुमव्ययं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् न ते यान्ति पराभवम् ॐ नमः इति। अर्जुन उवाच पद्मपत्र विशालाक्ष पद्मनाभ सुरोत्तमा भक्तानामनुरक्तानां त्राता भव जनार्दना। श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डवः सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशय ॐ नमः इति। व्यास उवाच वासनाद्वासुदेवस्य वासितं भुवनत्रयं सर्वभूतानि वासोऽसि वासुदेव नमोऽस्तु ते। श्रीवासुदेव नमोऽस्तु त ॐ नमः इति। पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकं पठ्यते पण्डितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो। ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने। श्रीराम नाम वरानन ॐ नमः इति। ब्रह्मोवाच नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। श्रीसहस्रकोटियुगधारिणे नमः ॐ नमः इति। सञ्जय उवाच यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। श्रीभगवानुवाच अन्यन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। आर्ताः विषण्णाः शिथिलाश्च भीताः
घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायणशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतेः स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। अस्य श्री हरिहरपुत्र सहस्रनाम स्तोत्रमाला मंत्रस्य अर्धनारीश्वर ऋषिः अनुष्टुप् छन्दः। श्री हरिहरपुत्रो देवता ह्रां बीजं ह्रीं शक्तिः ह्रूं कीलकम्। श्री हरिहरपुत्र प्रसाद सिद्ध्यर्थे जपे विनियोगः। न्यासः ह्रां अंगुष्ठाभ्यां नमः ह्रीं तर्जनीभ्यां नमः ह्रूं मध्यमाभ्यां नमः ह्रैं अनामिकाभ्यां नमः ह्रौं कनिष्ठिकाभ्यां नमः ह्रः करतलकरपृष्ठाभ्यां नमः। एवं हृदयादिन्यासः। ध्यानं ध्यायेदुमापतिरमापतिभाग्यपुत्रं वेत्रोज्ज्वलत्करतलं भसिताभिरामं विश्वैकवश्यवपुषं मृगया विनोदं वाञ्छानुरूपफलदं वरभूतनाथम् आश्यामकोमलविशालतनुं विचित्रवासोऽवसानमरुणोत्पलवामहस्तम् उत्तुङ्गरत्नमकुटं कुटिलाग्रकेशं शास्तारमिष्टवरदं शरणं प्रपद्ये। ॐ शिवपुत्रो महातेजा शिवकार्यदुरन्धरः शिवप्रदः शिवज्ञानी शैवधर्मसुरक्षकः शङ्खधारी सुराध्यक्षश्चन्द्रमौलिः सुरोत्तमः कामेशः कामतेजस्वी कामादिफलसंयुतः कल्याणः कोमलाङ्गश्च कल्याणफलदायकः करुणाब्धिः कर्मदक्षः करुणारससागरः जगत्प्रियो जगद्रक्षो जगदानन्ददायकः जयादिशक्तिसंसेव्यो जनाह्लादो जिगीषुकः जितेन्द्रियो जितक्रोधो जितदेवारिसङ्घकः जैमिन्यादृशि संसेव्यो जरामरणनाशकः जनार्दनसुतो ज्येष्ठो ज्येष्ठादिगणसेवितः जन्महीनो जितामित्रो जनकेनाभिपूजितः परमेष्ठी पशुपतिः पङ्कजासनपूजितः पुरहन्ता पुरत्राता परमैश्वर्यदायकः पवनादिसुरैः सेव्यः पञ्चब्रह्मपरायणः पार्वतीतनयो ब्रह्मपरानन्दः परात्परः ब्रह्मिष्ठो ज्ञाननिरतो गुणागुणनिरूपकः गुणाध्यक्षो गुणनिधिः गोपालेनाभिपूजितः गोरक्षको गोधनदो गजारूढो गजप्रियः गजग्रीवो गजस्कन्धो गभस्तिर्गोपतिः प्रभुः ग्रामपालो गजाध्यक्षो दिग्गजेनाभिपूजितः गणाध्यक्षो गणपतिर्गवाम्पतिरहर्पतिः जटाधरो जलनिभो जैमिन्यैरभिपूजितः जलन्धरनिहन्ता च शोणाक्षः शोणवासकः सुराधिपः शोकहन्ता शोभाक्षः सूर्यतेजसः सुरार्चितः सुरैर्वन्द्यः शोणाङ्गः शाल्मलीपतिः सुज्योतिश्चरवीरघ्नश्चरच्चन्द्रनिभाननः सनकादिमुनिध्येयः सर्वज्ञानप्रदो विभुः हलायुधो हंसनिभो हा हा हू हू मुखस्तुतः हरिर्हरप्रियो हंसो हर्यक्षासनतत्परः पावनः पावकनिभो भक्तपापविनाशनः भसिताङ्गो भयत्राता भानुमान् भयनाशनः
त्रिपुण्डकस्त्रिनयनस्त्रिपुण्ड्राङ्कितमस्तकः त्रिपुरघ्नो देववरो देवारिकुलनाशकः देवसेनाधिपस्तेजस्तेजो राशिर्दशाननः दारुणो दोषहन्ता च दोर्दण्डो दण्डनायकः धनुष्पाणिर्धराध्यक्षो धनिको धर्मवत्सलः धर्मज्ञो धर्मनिरतो धनुःशास्त्रपरायणः स्थूलकर्णस्थूलतनुस्थूलाक्षस्थूलबाहुकः तनुत्तमस्तनुत्राणस्तारकस्तेजसाम्पतिः योगीश्वरो योगनिधिर्योगीशो योगसंस्थितः मन्दारवाटिकामत्तो मलयाचलवासभूः मन्दारकुसुमप्रख्यो मन्दमारुतसेवितः महाभासो महावक्षा मनोहारमदार्चितः महोन्नतो महाकायो महानेत्रो महाहनुः मरुत्पूज्यो मानधनो मोहनो मोक्षदायकः मित्रो मेधा महौजस्वी महावर्षप्रदायकः भाषको भाष्यशास्त्रज्ञो भानुमान् भानुतेजसः भिषग्भवानिपुत्रश्च भवतारणकारणः नीलाम्बरो नीलनिभो नीलग्रीवो निरञ्जनः नेत्रत्रयो निषादज्ञो नानारत्नोपशोभितः रत्नप्रभो रमापुत्रो रमया परितोषितः राजसेव्यो राजधनः रणदोर्दण्डमण्डितः रमणो रेणुकासेव्यो रजनीचरधारणः ईशान इभराट्सेव्य ईशणात्रयनाशनः इडावासो हेमनिभो हैमप्राकारशोभितः हयप्रियो हयग्रीवो हंसो हरिहरात्मजः हाटकस्फटिकप्रख्यो हंसारूढेन सेवितः वनवासो वनाध्यक्षो वामदेवो वराननः वैवस्वतपतिर्विष्णुः विराड्रूपो विशाम्पतिः वेणुनादो वरग्रीवो वराभयकरान्वितः वर्चस्वी विपुलग्रीवो विपुलाक्षो विनोदवान् वैरवारण्यवासश्च वामदेवेन सेवितः वेत्रहस्तो वेदनिधिर्वंशदेवो वराङ्गकः ह्रीङ्कारो ह्रीमनाहृष्टो हिरण्यो हेमसम्भवः हुताशो हुतनिष्पन्नो हुङ्काराकृतिसुप्रभः हव्यवाहो हव्यकरश्चाट्टहासो पराहतः अणुरूपो रूपकरश्चाजरो तनुरूपकः हंसमन्त्रश्च हुतभुक् हेमाम्बरः सुलक्षणः नीपप्रियो नीलवासा निधिपालो निरातपः क्रोडहस्तस्तपस्त्राता तपो रक्षस्तपाह्वयः मूर्धाभिषिक्तो मानी च मन्त्ररूपो मृडो मनुः मेधावी मेधसो मुष्णुः मकरो मकरालयः मार्ताण्डो मञ्जुकेशश्च मासपालो महौषधिः श्रोत्रियः शोभमानश्च सविता सर्वदेशिकः चन्द्रहासश्च मशक्तश्च शिभासश्च माधिकः सुदन्तः सुकपोलश्च षड्वर्णः सम्पदोऽधिपः गरलः कालकण्ठश्च गोनेता गोमुखप्रभुः कौशिकः कालदेवश्च क्रोशकः क्रौञ्चभेदकः क्रियाकरः कृपालुश्च करवीरकरेरुहः कन्दर्पदर्पहारी च कामदाता कपालकः कैलासवासो वरदो विरोचनो विभावसुः बभ्रुवाहो बलाध्यक्षः फणामणिविभूषणः सुन्दरः सुमुखः स्वच्छः सभासश्च सभाकरः शरानिवृत्तश्चक्राप्तश्चरणागतपालकः तीक्ष्णदंष्ट्रो दीर्घजिह्वः पिङ्गलाक्षः पिशाचः अभेद्यश्चाङ्गदार्ढश्च भोजपालोऽधभूपतिः कृध्रनासो विषह्यश्च दिग्देशो दैन्यदाहकः बडबापूरितमुखो व्यापको विषमोचकः हसन्तः समरक्रुद्धः पुङ्गवः पङ्कजासनः विश्वदर्पो निश्चिताज्ञो नागाभरणभूषितः भरतो भैरवाकारो भरणो वामनक्रियः सिंहास्य सिंहरूपश्च सेनापतिः सकारकः सनातनः सिद्धरूपी सिद्धधर्मपरायणः आदित्यरूपश्चापघ्नश्चामृताब्धिनिवासभूः युवराजो योगिवर्य उषस्तेजा उडुप्रभः देवादिदेवो दैवज्ञस्ताम्रोष्टस्ताम्रलोचनः पिङ्गलाक्षः पिञ्चचूडः फणामणिविभूषितः
भुजङ्गभूषणो भोगो भोगानन्दकरो व्ययः पञ्चहस्तेन सम्पूज्यः पञ्चबाणेन सेवितः भवः शर्वो भानुमयः प्राजापत्यस्वरूपकः स्वच्छन्दश्चन्दश्चास्त्रज्ञो दान्तो देवमनुप्रभुः दशभुक् दशाध्यक्षो दानवानां विनाशनः सहस्राक्षश्चरोत्पन्नश्चतानन्दसमागमः कृध्राद्रिवासो गम्भीरो गन्धग्राहो गणेश्वरः गोमेधो गण्डकावासो गोकुलैः परिवारितः परिवेशः पदज्ञानी प्रियङ्गुद्रुमवासकः गुहावासो गुरुवरो वन्दनीयो वदान्यकः वृत्ताकारो वेणुपाणिर्वीणादण्डधरो हरः हैमीड्यो होतृशुभगो हौत्रज्ञश्चौजसां पतिः पवमानः प्रजातन्तुप्रदो दण्डविनाशनः निमीड्यो निमिषार्धज्ञो निमिषाकारकारणः लिगुडाभोल्लिडाकारो लक्ष्मीवन्द्यो वरप्रभुः इडाज्ञः पिङ्गळावासः सुषुम्ना मध्यसम्भवः भिक्षाटनो भीमवर्चा वरकीर्तिः सभेश्वरः वाचातीतो वरनिधिः परिवेत्ता प्रमाणकः अप्रमेयो निरुद्धश्चाप्यनन्तादित्यसुप्रभः वेषप्रियो विषग्राहो वरदानकरोत्तमः विपिनो वेदसारश्च वेदान्तैः परितोषितः वक्रागमो वर्चवचा बलदाता विमानवान् वज्रकान्तो वंशकरो वटुरक्षा विशारदः वप्रक्रीडो विप्रपूज्यो वेलाराशिश्चलालकः कोलाहलः क्रोडनेत्रः क्रोडास्यश्च कपालभृत् कुञ्जरेड्यो मञ्जुवासः क्रियमाणः क्रियाप्रदः क्रीडानाथः कीलहस्तः क्रोशमानो बलाधिकः कनको होतृभागी च खवासः खचरः खगः गणको गुणनिर्दुष्टो गुणत्यागी कुशाधिपः पाटलः पत्रधारी च पलाशः पुत्रवर्धनः पितृसच्चरितः प्रेष्ठः पापभस्मा पुनः शुचिः फालनेत्रः फुल्लकेशः फुल्लकल्हारभूषितः फणिसेव्यः पट्टभद्रः पटुर्वाग्मी वयोधिकः चोरनाट्यश्चोरवेशश्चोरज्ञश्चौर्यवर्धनः चञ्चलाक्षश्चामरको मरीचिर्मदगामिकः मृडाभोमेशवाहश्च मैथिल्यो मोचको मनुः मनुरूपो मन्त्रदेवो मन्त्रराशिर्महादृढः स्थूपिज्ञो धनदाता च देववन्द्यश्च तारणः यज्ञप्रियो यमाध्यक्ष इभ क्रीड इभेक्षणः दधिप्रियो दुराधर्षो दारुपालो दनूजः दामोदरो दामधरो दक्षिणामूर्तिरूपकः शचीपूज्यः शङ्खकर्णश्चन्द्रचूडो मनुप्रियः गुडरूपो गुडाकेशः कुलधर्मपरायणः कालकण्ठो गाढगात्रो गोत्ररूपः कुलेश्वरः आनन्दभैरवाराध्यो हयमेधफलप्रदः दध्यन्नासक्तहृदयो गुडान्नप्रीतमानसः कृतान्नासक्तहृदयो गौराङ्गो गर्वभञ्जकः गणेशपूज्यो गगनः गणानां पतिरूर्जितः छद्महीनश्च शिरदः शत्रूणां पतिरङ्गिराः चराचरमयः शान्तश्चरभेषः सतातपः वीराराध्यो वक्रगमो वेदाङ्गो वेदपारगः पर्वतारोहणः पूषा परमेशः प्रजापतिः भावज्ञो भवरोगघ्नो भवसागरतारणः चिदग्निदेहश्चिद्रूपश्चिदानन्दश्चिदाकृतिः नाट्यप्रियो नरपतिर्नरनारायणार्चितः निषादराजो निहारो नेष्टा निष्ठुरभाषणः निम्नप्रियो नीलनेत्रो नीलाङ्गो नीलकेशकः सिंहाक्षः सर्वविघ्नेशः सामवेदपरायणः सनकादिमुनिध्येयः शर्वरीशः षडाननः सुरूपः सुलभः स्वर्गश्चचीनाथेन पूजितः काकिनः कामदहनो दग्धपापोधराधिपः दामग्रन्थीशतस्त्रीशस्तन्त्रीपालश्च तारकः ताम्राक्षस्तीक्ष्णदंष्ट्रश्च तिलभोज्यस्तिलोदरः माण्डुकर्णो मृडाधीशो मेरुवर्णो महोदरः मार्ताण्डभैरवाराध्यो मणिरूपो मरुद्वहः माशप्रियो मधुपानो मृणालो मोहिनीपतिः
महाकामेशतनयो माधवो मदगर्वितः मूलाधाराम्बुजावासो मूलविद्यास्वरूपकः स्वाधिष्ठानमयस्वस्थः स्वस्तिवाक्यश्रुवायुधः मणिपूराब्जनिलयो महाभैरवपूजितः अनाहताब्जरसिको ह्रीङ्काररसवेशलः भ्रूमध्यवासो भ्रूकान्तो भरद्वाजप्रपूजितः सहस्राराम्बुजावासः सविता सामवाचकः मुकुन्दश्च गुणातीतो गुणपूज्यो गुणाश्रयः धन्यश्च धनभृद्दाहो धनदानकराम्बुजः महाशयो महातीतो मायाहीनो मदार्चितः माठरो मोक्षफलदः सद्वैरिकुलनाशनः पिङ्गळः पिञ्चचूडश्च पिशिताशपवित्रकः पायसान्नप्रियः पर्वपक्षमासविभाजकः वज्रभूषो वज्रकायो विरिञ्चो वरवक्षणः विज्ञानकलिकाबन्धो विश्वरूपप्रदर्शकः दम्भग्नो दमघोषघ्नो दासपालस्तपौजसः द्रोणकुम्भाभिषिक्तश्च द्रोहिनाशस्तपातुरः महावीरेन्द्रवरदो महासंसारनाशनः लाकिनी हाकिनी लब्धो लवणाम्बोधितारणः काकिलः कालपाशग्नः कर्मबन्धविमोचकः मोचको मोहनिर्भिन्नो भगाराध्यो बृहत्तनुः अक्षयो क्रूरवरदो वक्रागमविनाशनः डाकिनः सूर्यतेजस्वी सर्पभूषश्च सद्गुरुः स्वतन्त्रः सर्वतन्त्रेशो दक्षिणादिगधीश्वरः सच्चिदानन्दकलिकः प्रेमरूपः प्रियङ्करः मिथ्या जगदधिष्ठानो मुक्तिदो मुक्तिरूपकः मुमुक्षुः कर्मफलदो मार्गदक्षोधकर्मठः महाबुद्धो महाशुद्धः शुकवर्णः शुकप्रियः सोमप्रियस्वरप्रीतः पर्वाराधनतत्परः अजपोजनहंसश्च हलप्राणिप्रपूजितः अर्चितो वर्धनो वाग्मी वीरवेषो विधुप्रियः लास्यप्रियो लयकरो लाभालाभविवर्जितः पञ्चाननः पञ्चगूढः पञ्चयज्ञफलप्रदः पाशहस्तः पावकेशः पर्जन्यः समगर्जनः पापारिः परमोदारः प्रजेशः पङ्कनाशनः नष्टकर्मा नष्टवैर इष्टसिद्धिप्रदायकः नागाधीशो नष्टपाप इष्टनामविधायकः सामरश्चाश्च प्रमेयः पाषण्डी पर्वतप्रियः पञ्चकृत्यपरः पाता पञ्चपञ्चातिशायिकः पद्माक्षः पद्मवदनः पावकाभः प्रियङ्करः कार्तस्वराङ्गो गौराङ्गो गौरीपुत्रो धनेश्वरः गणेशाश्लिष्टदेहश्च सीतांशुः शुभदीधितिः दक्षध्वंसो दक्षकरो वरः कात्यायनीसुतः सुमुखो मार्गणो गर्भो गर्वभङ्गः कुशासनः कुलपालपतिश्रेष्ठो पवमानः प्रजाधिपः दर्शप्रियो निर्विकारो दीर्घकायो दिवाकरः भेरीनादप्रियो वृन्दो बृहत्सेनः सुपालकः सुब्रह्मा ब्रह्मरसिको रसज्ञो रजताद्रिभाः तिमिरघ्नो मिहिराभो महानीलसमप्रभः श्रीचन्दनविलिप्ताङ्गः श्रीपुत्रस्त्रीतरुप्रियः लाक्षावर्णो लसत्कर्णो रजनीध्वंसि सन्निभः बिन्दुप्रियोऽम्बिकापुत्रो बैन्दवो बलनायकः आपन्नतारकः सप्तः सप्तकृच्छफलप्रदः मरुद्धृधो महाखर्वश्चीरवासा शिखिप्रियः आयुष्माननखो दूत आयुर्वेदपरायणः हंसः परमहंसाश्चाप्यवधूताश्रमप्रियः आशुवेगोऽश्वहृदयो हयधैर्यफलप्रदः सुमुखो दुर्मुखो विघ्नो निर्विघ्नो विघ्ननाशनः आर्यो नाधोर्यमाभासः फल्गुणः फाललोचनः अरातिघ्नो घनग्रीवो ग्रीष्मसूर्यसमप्रभः किरीटी कल्पशास्त्रज्ञः कल्पानलविधायकः ज्ञानविज्ञानफलदो विरिञ्चारिविनाशनः वीरमार्ताण्डवरदो वीरबाहुश्च पूर्वजः वीरसिंहासनो विज्ञो वीरकार्त्योस्तदानवः नरवीरसुहृद्भ्राता नागरत्नविभूषितः वाचस्पतिः पुरारातिः संवर्तः समरेश्वरः उरुवाग्मीहुमापुत्र उडुलोकसुरक्षकः शृङ्गाररससम्पूर्णः सिन्दूरतिलकाङ्कितः
कुङ्कुमाङ्कितसर्वाङ्गः कालकेयविनाशनः मत्तनागप्रियो नेता नागगन्धर्वपूजितः सुस्वप्नबोधको बोधो गौरी दुःस्वप्ननाशनः चिन्ताराशिपरिध्वंसी चिन्तामणिविभूषितः चराचरजगत्स्रष्टा चलत्कुण्डलकर्णयुक् मुकुरास्यो मूलनिधिर्निधिद्वयनिषेवितः नीराजनप्रीतमनः नीलनेत्रो नयप्रदः केदारेशः किरातश्च कालात्मा कल्पविग्रहः कल्पान्तभैरवाराध्यः काकपत्रशरायुधः कलाकाष्ठास्वरूपश्च ऋतुवर्षादिमासवान् दिनेशमण्डलावासो वासवादिप्रपूजितः बहुलस्तम्भकर्मज्ञः पञ्चाशद्वर्णरूपकः चिन्ताहीनश्चिदाक्रान्तः चारुपालो हलायुधः बन्धूककुसुमप्रख्यः परगर्वविभञ्जनः विद्वत्तमो विरादघ्नः सच्चित्रश्चित्रकर्मकः सङ्गीतलोलुपमनः स्निग्धगम्भीरगर्जितः तुङ्गवक्त्रस्तवरसश्चाभ्राभो भ्रमरेक्षणः लीलाकमलहस्ताब्जो बालाकुन्दविभूषितः लोध्रप्रसवशुद्धाभश्चिरीशकुसुमप्रियः त्रासत्राणकरस्तत्त्वं तत्त्ववाक्यार्थबोधकः वर्षीयांश्च विधिस्तुत्यो वेदान्तप्रतिपादकः मूलभूतो मूलतत्त्वं मूलकारणविग्रहः आदिनाथोक्षयफलपाणिर्जन्मापराजितः गानप्रियो गानलोलो महेशो विज्ञमानसः गिरिजास्तन्यरसिको गिरिराजवरस्तुतः पीयूषकुम्भहस्ताब्जः पाशत्यागी चिरन्तनः सुधालालसवक्त्राब्जः सुरद्रुमफलेप्सितः रत्नहाटकभूषाङ्गो रावणादिप्रपूजितः कनत्कालेशसुप्रीतः क्रौञ्चगर्वविनाशनः अशेषजनसम्मोह आयुर्विद्याफलप्रदः अवबद्धदुकूलाङ्गो हारालङ्कृतकन्धरः केतकीकुसुमप्रीतः कलभैः परिवारितः केकाप्रियः कार्तिकेयः सारङ्गनिनदप्रियः चातकालापसन्तुष्टश्चमरीमृगसेवितः आम्राकूटाद्रिसञ्चारी चाम्नायफलदायकः धृताक्षसूत्रपाणिश्चाप्यक्षिरोगविनाशनः मुकुन्दपूज्यो मोहाङ्गो मुनिमानसतोषितः तैलाभिषिक्तसुशिरास्तर्जनीमुद्रिकायुतः तटातकामनः प्रीतस्तमो गुणविनाशनः अनामयोऽप्यनादर्शश्चार्जुनाभोहुतप्रियः षाड्गुण्यपरिसम्पूर्णः सप्ताश्वादिग्रहैस्तुतः वीतशोकः प्रसादज्ञः सप्तप्राणवरप्रदः सप्तार्चिश्च त्रिनयनस्त्रिवेणीफलदायकः कृष्णवर्त्मा वेदमुखो दारुमण्डलमध्यगः वीरनूपुरपादाब्जो वीरकङ्कणपाणिमान् विश्वमूर्तिः शुद्धमुखः शुद्धभस्मानुलेपनः शुम्भध्वंसिनी सम्पूज्यो रक्तबीजकुलान्तकः निषादादिस्वरप्रीतः नमस्कारफलप्रदः भक्तारिपञ्चतादायि सज्जीकृतशरायुधः अभयङ्करमन्त्रज्ञः कुब्जिकामन्त्रविग्रहः धूम्रस्तच्चोग्रतेजस्वी दशकण्ठविनाशनः आशुगायुधहस्ताब्जो गदायुधकराम्बुजः पाशायुधसुपाणिश्च कपालायुधसद्भुजः सहस्रशीर्षवदनः सहस्रद्वयलोचनः नानाहेतिर्धनुष्पाणिः नानास्रग्भूषणप्रियः आश्यामकोमलतनुरारक्तापाङ्गलोचनः द्वादशाहक्रतुप्रीतः पौण्डरीकफलप्रदः आप्तोर्यामक्रतुमयश्चयनादिफलप्रदः पशुबन्धस्य फलदो वाजपेयात्मदैवतः आब्रह्मकीटजननावनात्मा चम्पकप्रियः पशुपाशविभागज्ञः परिज्ञानप्रदायकः कल्पेश्वरः कल्पवर्यो जातवेदाप्रभाकरः कुम्भीश्वरः कुम्भपाणिः कुङ्कुमाक्तललाटकः शिलीध्रपत्रसङ्काशः सिंहवक्त्रप्रमर्दनः कोकिलक्वणनाकर्णी कालनाशनतत्परः नैयायिकमतघ्नश्च बौद्धसङ्घविनाशनः धृतहेमाब्जपाणिश्च होमसन्तुष्टमानसः पितृयज्ञस्य फलदः पितृवज्जनरक्षकः
पदातिकर्मनिरतः पृषदाज्यप्रदायकः महासुरवधोद्युक्तस्वास्त्रप्रत्यस्त्रवर्षकः महावर्षतिरोधानः नागाधृतकराम्बुजः नमः स्वाहा वषट्वौषट्पल्लवप्रतिपादकः महिरस्सदृशग्रीवो महिरस्सदृशस्तवः तन्त्रीवादनहस्ताग्रः सङ्गीतप्रीतमानसः चिदंशमुकुरावासो मणिकूटाद्रिसञ्चरः लीलासञ्चारतनुको लिङ्गशास्त्रप्रवर्तकः राकेन्दुद्युतिसम्पन्नो यागकर्मफलप्रदः मैनाकगिरिसञ्चारी मधुवंशविनाशनः तालखण्डपुरावासः तमालनिभतैजसः इति श्रीहरिहरपुत्रसहस्रनामस्तोत्रम्। तुलसी माता वंदनमु मोक्षदायि हरिचंदनमु पुण्यसतुलचे पूजलनंदे विष्णु विलासिनि वंदनमु तुलसी माता वंदनमु मोक्षदायि हरिचंदनमु पुण्यसतुलचे पूजलनंदे विष्णु विलासिनि वंदनमु तुलसी माता वंदनमु मोक्षदायि हरिचंदनम्। मूलमुनंदु ब्रह्मतत्त्वमै मध्यभागमुन विष्णुरूपमु अग्रभागमुन शिवरूपमुतो शोभितమైతివి నీవమ్మా ఇంటి ముంగిటను ఉండిన చాలు సర్వశుభాలను కూర్చెదవు నీ సన్నిధిలో సర్వతీర్థములు నీ ముంగిట నుందురు దేవతలు తులసి మాతా వందనము మోక్షదాయి హరిచందనము పుణ్యసతులచే పూజలనంది విష్ణు విలాసిని వందనము తులసి మాతా వందనము మోక్షదాయి హరిచందనము। తత్వజ్ఞానము నిచ్చిన దేవివి యోగధ్యేయము కలిగించి సీతా దుఃఖము శమింపజేసిన మునిజన వందిని హరిప్రియా పడతుల భాగ్యము పండించెదవు పసుపు కుంకుమలు నిలిపెదవు ముత్తైదువులకు ముత్తైదువుగా పూజలనందే పావన జనని తులసి మాతా వందనము మోక్షదాయి హరిచందనము పుణ్యసతులచే పూజలనంది విష్ణు విలాసిని వందనము తులసి మాతా వందనము మోక్షదాయి హరిచందనము। ధర్మధ్వజునకు ఆత్మజవోచు లక్ష్మీ అంశను పుట్టితివి మాధవి మాతా నీకు తల్లిగా కారణ జన్మము నొందితివి బదరీ వనమున తపమును చేసి బ్రహ్మవరమునే పొందితివి విష్ణుదేవుడే నీకు భర్తగా మనోభీష్టము పొందితివి తులసి మాతా వందనము మోక్షదాయి హరిచందనము పుణ్యసతులచే పూజలనంది విష్ణు విలాసిని వందనము తులసి మాతా వందనము మోక్షదాయి హరిచందనము। వెన్నుని మెడలో తులసిదామిగా ఆమోదమునే కూర్చితివి తులసి దళమే విష్ణు ప్రసాదము
పావనకరమది శుభకరము. విష్ణు శాపమున వృక్షముగాను పుడమిని నీవు పుట్టితివి. నారాయణుపై మనస్సు నుంచి విరహ వేదనను పొందితివి. తులసి మాతా వందనము, మోక్షదాయి హరిచందనము. పుణ్య సతులచే పూజల నంది విష్ణు విలాసిని వందనము. తులసి మాతా వందనము, మోక్షదాయి హరిచందనము. విరహము తోడను వన విహారము చేయుచున్న ఆ సమయమున శంఖచూడుడను రాక్షసుడొచ్చెను నీపై మోహము జనించి. ఇరువురి మాటల కలయికలోన మనసులు రెండు ముడిపడగా మిమ్ముల చూసిన నారదుడపుడు వివాహమగునని దీవించే. తులసి మాతా వందనము, మోక్షదాయి హరిచందనము. పుణ్య సతులచే పూజల నంది విష్ణు విలాసిని వందనము. తులసి మాతా వందనము, మోక్షదాయి హరిచందనము. గాంధర్వమున వివాహమాడి శంఖచూడునకు పత్ని వైతివి. శంఖచూడుడే ఔద్ధత్యముతో అమరుల తోడను పోరాడే. యుద్ధమునందు నిర్జరులంతా చిత్తు చిత్తుగా ఓడితిరి. నాకలోకమే భయకంపితమై చింతితమయ్యను ప్రతీక్షణం. తులసి మాతా వందనము, మోక్షదాయి హరిచందనము. పుణ్య సతులచే పూజల నంది విష్ణు విలాసిని వందనము. తులసి మాతా వందనము, మోక్షదాయి హరిచందనము. కాళిక దేవిని అమరులు కోరగ రణమును చేయగ తావిచ్చే. శంఖచూడుని వీర విహారము చూసి వెడలెను కాళిక దేవి. పూర్వభవమున బృందగ పుట్టి జలంధరాఖ్యుని చేపట్టి పాతివ్రత్యము నెరపిన స్త్రీగా పురాణ ప్రసిద్ధ తొందితివి. తులసి మాతా వందనము, మోక్షదాయి హరిచందనము. పుణ్య సతులచే పూజల నంది విష్ణు విలాసిని వందనము. తులసి మాతా వందనము, మోక్షదాయి హరిచందనము. మన్మథ దహనం చేసిన శివుని త్రినేత్ర జ్వాలలు ప్రభవించి సంద్రమందున పడెనొక జ్వాల ఘోర శబ్దమును గావించి. ఆ శబ్దమునకు లోకములన్నీ భయకంపితమై వణకంగా దేవతలందరూ ఒక చోట చేరి బ్రహ్మ శరణునే పొందితిరి. తులసి మాతా వందనము, మోక్షదాయి హరిచందనము. పుణ్య సతులచే పూజల నంది విష్ణు విలాసిని వందనము. తులసి మాతా వందనము, మోక్షదాయి హరిచందనము. బ్రహ్మ ఎప్పుడు అమరుల తోడ కడలి వద్దకు చేరంగా సముద్రరాజు సుతునిని చూపి నామింబిడమని ప్రార్థించే. విధాత ఎప్పుడు కడలి సుతునకు జలంధరునిగా పేర్వెట్టే. సర్వదేవతల భయమే లేదని వరమును కూడా తానిచ్చే. తులసి మాతా వందనము, మోక్షదాయి హరిచందనము. పుణ్య సతులచే పూజల నంది విష్ణు విలాసిని వందనము. తులసి మాతా వందనము,
గర్వమున జలంధరుండు విర్రవీగుచూ తానుండే శివుని చేతిలో మరణము కలగని విధాత ఎప్పుడు వాకృచ్చే వరమును ఒసగిన బ్రహ్మదేవుడు కాలనేమిని పిలిపించి తన కుమార్తెయగు బృంద తోడను జలంధరునికి పెంటి చేసెను. తులసీ మాతా వందనము మోక్షదాయి హరిచందనము పుణ్య సతులచే పూజలనంది విష్ణు విలాసిని వందనము. తులసీ మాతా వందనము మోక్షదాయి హరిచందనము. జలంధరుడు ఒక రాక్షసరాజు ఇంద్రుని కాతడు దీర్ఘ విరోధి ఇంద్రుని తోడా జలంధరుండు వైరము పూనుచు తలపడెను. జలంధరుని బల పరాక్రములు చూచిన సురపతి భీతిల్లి విష్ణుదేవుని శరణు జొచ్చెను సర్వధామమును రక్షింప. తులసీ మాతా వందనము మోక్షదాయి హరిచందనము పుణ్య సతులచే పూజలనంది విష్ణు విలాసిని వందనము. తులసీ మాతా వందనము మోక్షదాయి హరిచందనము. జలంధరునితో పోరిన విష్ణువు అచ్చెరు వందెను తక్షణమే ఏదో వరము కోరుకొమ్మని జలంధరునితో తాపలికే. విష్ణుని మాటలు విన్నయాతడు లక్ష్మీ తోడను వచ్చియుండుము మా గృహమును కళతో నింపుము నేను మానెదను యుద్ధము ఇప్పుడు. తులసీ మాతా వందనము మోక్షదాయి హరిచందనము పుణ్య సతులచే పూజలనంది విష్ణు విలాసిని వందనము. తులసీ మాతా వందనము మోక్షదాయి హరిచందనము. అమరుల పక్షము పోరు సల్పుటకు యుద్ధ నాయకుడు లేకుండే అంత వచ్చెను నారదుడచటికి వివరమునంతయు గ్రహించే. జలంధరుని గర్వమణచగా వేల్పుల లోకము రక్షింప వ్యూహము పన్నెను నారదుడు చెలిమిని చేసెను మునివరుడు. తులసీ మాతా వందనము మోక్షదాయి హరిచందనము పుణ్య సతులచే పూజలనంది విష్ణు విలాసిని వందనము. తులసీ మాతా వందనము మోక్షదాయి హరిచందనము. జలంధరుని అంతము చేయగ ప్రయత్న విధిని చేకూర్చి జలంధరునికి ఈర్ష్య పుట్టగా మాటలు కొన్ని మాట్లాడి జలంధరాని సంపదలన్నీ స్తుతి పాత్రములని తాపలికే. అన్నీ ఉన్నా ఏమి లాభము జాయారత్నము లేకున్నా. తులసీ మాతా వందనము మోక్షదాయి హరిచందనము పుణ్య సతులచే పూజలనంది విష్ణు విలాసిని వందనము. తులసీ మాతా వందనము మోక్షదాయి హరిచందనము. దానికోసమే ప్రయత్నించుము శ్మశానవాసి శివుని భార్యను తెచ్చి ఉంచుము నీ ఇంట నీ వైభవమును చూపించు. పార్వతి కొరకు జలంధరుండు శివునికి వార్తను పంపించే. పార్వతి నిటకు పంపించనిచో యుద్ధము చేయుము నా తోడా. తులసీ మాతా వందనము మోక్షదాయి హరిచందనము
పుణ్యసతులచే పూజలనందే విష్ణు విలాసిని వందనము తులసి మాతా వందనము మోక్షదాయి హరిచందనం జలంధరునికి కృత్తివాసునికి రణమే జరిగెను ఘోరముగా మృత్యుంజయునితో పోరు కష్టమని జలంధరుండు చింతించే కామరూపమును ధరించెనాతడు శివుని వేషమున చనినప్పుడు మాయా గణపతులైరి రక్కసులు పార్వతి చెంతకు పోయితిరి తులసి మాతా వందనము మోక్షదాయి హరిచందనము పుణ్యసతులచే పూజలనందే విష్ణు విలాసిని వందనము తులసి మాతా వందనము మోక్షదాయి హరిచందనం వారిలో ఒకడు మాయా గణపతి పార్వతీదేవికి ప్రణమిల్లి శివుడే నీకై వచ్చినంచును అసత్యమాడెను ఆ క్షణము అట్లు పలికిన ఆ సమయమున మాయా గణపతి స్తంభించే అదిగాంచిన ఆయపర్ణయపుడు మాయాకృతమని గ్రహించే తులసి మాతా వందనము మోక్షదాయి హరిచందనము పుణ్యసతులచే పూజలనందే విష్ణు విలాసిని వందనము తులసి మాతా వందనము మోక్షదాయి హరిచందనం రాక్షసుడైన జలంధరుండు తనను చెరచగా వచ్చెనని తెలిసి భయమున పార్వతి అప్పుడు విష్ణుదేవునిని ప్రార్థించే పార్వతి ప్రార్థన విన్న విష్ణువు కర్తవ్యమును కాంక్షించే బృంద సతీత్వము చెరచిరమ్మని పార్వతి కోరెను విష్ణువును తులసి మాతా వందనము మోక్షదాయి హరిచందనము పుణ్యసతులచే పూజలనందే విష్ణు విలాసిని వందనము తులసి మాతా వందనము మోక్షదాయి హరిచందనం విజయము పొందిన జలంధరుని వలె విష్ణువు వేషము ధరించే భర్తాగమమని భ్రమపడి బృంద విష్ణు మాయలో రమించే చివరకు నిజమును తెలిసిన బృంద పాతివ్రత్యము భంగపడినని ఆత్మాహుతితో మరణించే చితాభస్మమై మిగిలిన చోట తులసి మాతా వందనము మోక్షదాయి హరిచందనము పుణ్యసతులచే పూజలనందే విష్ణు విలాసిని వందనము తులసి మాతా వందనము మోక్షదాయి హరిచందనం చితాభస్మమే పడిన చోటున అమరులు గింజలు చల్లిరట గింజలు పడిన చోటున మొలిచెను తులసి రావి మాలతులు పరంజ్యోతివి యజ్ఞరూపిణివి నిరీశ్వరాకృతి నీవమ్మా నిరంతరామృత సంజీవినివి నిర్మల మానసి వందనము తులసి మాతా వందనము మోక్షదాయి హరిచందనము పుణ్యసతులచే పూజలనందే విష్ణు విలాసిని వందనము తులసి మాతా వందనము మోక్షదాయి హరిచందనం సంసారార్ణవ దుఃఖ వినాశిని సృష్టి స్థితి లయకారిణివి
ప్రపంచ వైష్ణవి నీవు సకల శుభంకరి వందనము హరితదళామల కాంతి లక్షిత ఔషధ గుణగణ శోభినివి శక్తివి నీవే భక్తివి నీవే స్త్రీ జన కామిని వందనము తులసి మాతా వందనము మోక్షదాయి హరిచందనము పుణ్య సతులచే పూజల నంది విష్ణు విలాసిని వందనము తులసి మాతా వందనము మోక్షదాయి హరిచందనము చిదానందము చిద్ఘన రూపము చిన్మయ రూపిణి చిరంతని చిత్కళ శోభిత చిదాకాశమై అవ్యయ శాంతిద వందనము త్రిలోక జనని త్రిమూర్తి పాలిని త్రికాల జ్ఞానివి త్రిభువన పోషణ అచ్యుతరాణి ఆనందవర్ధిని అమర వినోదిని వందనము తులసి మాతా వందనము మోక్షదాయి